සියලුම දෙවි දේවතාවුන් වහන්සේලාගේ ආශිර්වාදය උදා කරවා ගැනීමටත් පුද්ගල ආකර්ෂණය ඇති කරවා ගැනීමටත් මේ ජීවම් කරන ලද තෙල් බිඳුවක් ඔබත් රන් පෑසුරයක බහා ගෙල පැළඳීමෙන් ඔබේ ජීවිතයේ දියුණුව උදා කරවා ගත හැක. बुद्धो मे शरणं वरं गच्छामि शरणं बुद्धं नास्ति तुय्यं भयं सदा धम्मो त्रिलोक शरणो धम्मो सूर्यो तमोनुदो एवं तं शरणं केमं धम्मो ते शरणं वरं गच्छामि शरणं धम्मं नास्ति तुय्यं भयं सदा संगो त्रिलोक शरणो संगो सूर्यो तमोनुदो एवं तं शरणं केमं संगो मे शरणं वरं गच्छामि शरणं संगं नास्ति तुय्यं भयं सदा संकाशपेयं महादेवतिं तमोर्यं सर्वपापगणं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं सुहीरोधारणवसम्भवं नमामि सचिनं सोमं सौम्यगुणभोजनं धरणी गर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च तं मङ्गलप्रणमाम्यं प्रियं कुकलुकाच्चेपं प्रथमं बुधं सौम्य सौम्यं गुणोपेदं तं बुधौ प्रणमाम्यं देवानाञ्जनसिनाञ्च गुरुं काञ्चन सन्निभं बुद्धिभूतं तिलोकच्चन्तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रं भवत्तारं भार्गवं प्रणमाम्यं नीलाञ्जनसमाभासं रविपुत्रयमाग्रजं छायामार्तङ्गसम्भूतं तन्नमामि शनेश्वरं मर्दकाय महावीर्यं चन्द्रादित्यविमर्दनं शिखिगर्भसम्भूतं तं राव प्रणमाम्यं पलासकुसुमसङ्कासं तारकाग्रामस्तकं रौद्रं रौद्रात्मकं घोरं तं केतु प्रणमाम्यं जपाकुसुमसङ्कासं काचपेयं महाद्युतिं तमोर्यं सर्वपापगणं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोधारणवसम्भवं नमामि सचिनं सोमं सौम्यगुणभोजनं धरणी गर्भसम्भूतं विद्युत्कान्तिसम्प्रभं कुमारं शक्तिहस्तं च तं मङ्गलप्रणमाम्यं प्रियङ्गुकलुकाक्षेपं प्रथमं बुधं सौम्य सौम्यं गुणोपेदं तं बुधौ प्रणमाम्यं देवानाञ्च ऋषीणाञ्च गुरुं काञ्चन सन्निभं बुद्धिभूतं तिलोकच्चन्तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रं भवत्तारं भार्गवं प्रणमाम्यं नीलाञ्जनसमाभासं रविपुत्रयमाग्रजं छायामार्तङ्गसम्भूतं तन्नमामि शनेश्वरं मर्दकाय महावीर्यं चन्द्रादित्यविमर्दनं शिखिगर्भसम्भूतं तं राव प्रणमाम्यं पलासकुसुमसङ्कासं तारकाग्रामस्तकं रौद्रं रौद्रात्मकं घोरं तं केतु प्रणमाम्यम्।